ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ. ಜಯತು ಜಯತು ದೇವೋ ದೇವಕೀ ನಂದನೋಯಂ ಜಯತು ಜಯತು ಕೃಷ್ಣೋ ವೃಷ್ಣಿವಂಶ ಪ್ರದೀಪಃ ಜಯತು ಜಯತು ಮೇಘಶ್ಯಾಮಲಃ ಕೋಮಲಾಂಗಃ ಜಯತು ಜಯತು ಪೃಥ್ವೀ ಭಾರನಾಶೋ ಮುಕುಂದಃ. ಇದಾನಿಂ ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಂ ಪಶ್ಯन्तು. ಜಯತು ಜಯತು ದೇವಃ ದೇವಕೀನಂದನಃ ಅಯಂ ಜಯತು ಜಯತು ಕೃಷ್ಣಃ ವೃಷ್ಣಿವಂಶ ಪ್ರದೀಪಃ ಜಯತು ಜಯತು ಮೇಘಶ್ಯಾಮಲಃ ಕೋಮಲಾಂಗಃ ಕೋಮಲ ಅಂಗಃ ಇತಿ ಸಂಧಿವಿಚ್ಛೇದಃ. ಜಯತು ಜಯತು ಪೃಥ್ವೀಭಾರನಾಶಃ ಮುಕುಂದಃ. ಇದಾನಿಂ ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಅನ್ವಯಂ ಜಾನೀಮಃ. ಅಯಂ ದೇವಃ ದೇವಕೀನಂದನಃ ಜಯತು ಜಯತು ವೃಷ್ಣಿವಂಶ ಪ್ರದೀಪಃ ಕೃಷ್ಣಃ ಜಯತು ಜಯತು ಕೋಮಲಾಂಗಃ ಮೇಘಶ್ಯಾಮಲಃ ಜಯತು ಜಯತು ಪೃಥ್ವೀಭಾರನಾಶಃ ಮುಕುಂದಃ ಜಯತು ಜಯತು. अस्मिन् श्लोके श्रीकृष्णस्य प्रार्थना अस्ति. सः जगद्गुरुः वासुदेवः श्रीकृष्णः सर्वोत्कृष्टेन भवतु इति अत्र वर्णितः वर्तते. जयतु जयतु इति पुनः पुनः वयं वदामः. सर्वोत्कृष्टेन भवतु इत्यर्थः. अयं देवः एषः पूज्यः भगवान् देवकीनन्दनः देवक्याः पुत्रः कृष्णः जयतु जयतु. वृष्णिवंशप्रदीपः वृष्णि इति वंशे यः प्रकृष्टः दीपः आसीत्, प्रकाशकः आसीत्, अत्यन्त शोभायमानः आसीत्, तादृशः कृष्णः आकर्षकः वासुदेवः सर्वोत्कृष्टेन भवतु. जयतु जयतु. यस्य अंगानि कोमलानि सन्ति तादृशः कोमलांगः मेघश्यामलः मेघः इव श्यामलः यः वर्तते तादृशः देवः वासुदेवः जयतु जयतु सर्वोत्कृष्टेन भवतु. पृथ्वीभारनाशः यः धर्म संस्थापनार्थाय पुनः पुनः अत्र अवततार, भूमिं प्रति जगतः उद्धारार्थं भिन्न भिन्न रूपं धृत्वा आगतवान्. तेन सह पृथ्व्याः भारनाशनं कृतवान्. तादृशः मुकुन्दः कृष्णः जयतु जयतु सर्वोत्कृष्टेन भवतु इति सामान्यः भावः अत्र प्रस्तुतः. अयं श्लोकः मालिनी इति छन्दसि रचितः वर्तते. मालिनी छन्दसः लक्षणं तु ननमययुतेयं मालिनी भोगिलोकैः इति भवति. अत्र 15 अक्षराणि भवन्ति प्रत्येकं पादे. पुनरेकवारं छन्दसा रागेण गायाम. जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंश प्रदीपः जयतु जयतु मेघश्यामलः कोमलांगः जयतु जयतु पृथ्वी भारनाशो मुकुन्दः. श्लोकस्यास्य अभ्यासं कुर्वन्तु. शुभमस्तु. धन्यवादः.